नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः सङ्कर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः निरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षराय नमः नरसिंहाय नमः च्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः। आगमार्थं देवानां गमनार्थं रक्षां गुरुवे घण्टारवं तत्र देवताः करलाञ्चलमिति घण्टानादं कृत्वा प्रश्नकरोमि। अपसर्पन्तु ते भूता ये भूता भूमिसंस्थाः ये भूता विघ्नकर्तारस्तेन सन्तु शवाग्न्यापक्रामन्तु भूताद्या सर्वे ते भूमिभारकाः सर्वेषां विरोधेन पूजाकर्मसमारभेत वर्तुततालोका देवी त्वमिष्णादृता पुञ्जदार्यमां देवी पवित्रं कुरुजाश्रमनन्ताश्रयं नमः कूर्माश्रयं नमः कमलाश्रयं नमः योगाश्रयं नमः मध्ये श्रीपरमसुखाश्रयं नमः इत्यासनं परिकल्प्य प्राणानायम्य ओमापो ज्योतिरसोमृतं ब्रह्म भूर्भुवस्वरों भूर्भुवस्वरों कुसुमाक्षतां गृहीत्वा keep it left hand, will stay right? Keep it. Stay for that. Just take half an hour. Okay, half an hour. Okay. Is it okay for you? Yeah, I'll tell her. Okay. I'll tell her. Put on your right hand. Hmm? She's good. She's good. Yes, yes, yes. On this opposite. side. Put it in left hand and This side. put it in left hand. Opposite. Reverse. Reverse, yes. Oh. She was correct. ॐ श्री शुभाभ्यां शुभेशोपनिमुहूर्ते अद्य ब्रह्मणः परार्धे श्वेतपराकल्पे देवस्तुमन्वन्तरकलियुगे क्रौञ्चद्वीपेन्द्रखण्डे फ्लोडा क्षेत्रे ओर्लाण्डनगरे श्री शालिवाहनशकवर्षे विश्वापराभावनमसंवत्सरस्य उत्तरायण वसन्तऋतौ चैत्रमासे शुक्लपक्षे पञ्चम्यां चतुरविवासयुक्ताम् अपवर्णिनक्षत्रयुक्ताम् शुभयोग शुभकर्णा देवङ्गुणविशेषणविशिष्टामस्यां शुभतिथौ अस्य च मासि गोत्रोद्भवस्य काश्यपस्य गोत्रोद्भवस्य Prijma नामधेयस्य Kisu नामधेयस्य चैत्रां नामधेयस्य तिलक् नामधेयस्य कलावती नाम्न्याः वीरन् नामधेयस्य जोयल् नाम्न्याः सिरिडात् नाम्न्याः निर्वाणी नाम्न्याः साकुटुम्बस्य भट्वार् परिवार नामधेयस्य साकुटुम्बस्य सपरिवारस्य मम उपात्त समस्त दुरित क्षयद्वारा श्री परमेश्वर प्रीत्यर्थं महाकाली महालक्ष्मी महासरस्वती दुर्गा परमेश्वरी प्रीत्यर्थं वसन्तनवरात्रि अङ्गभूतं श्री दुर्गा प्रीत्यर्थं दुर्गा पूजाख्यं कर्म करिष्यमाणः यथाशक्ति दुर्गा होमाख्यं कर्म करिष्यमाणः आदौ निर्विघ्नता सिद्ध्यर्थम् उत्तरोत्तर अभिवृद्ध्यर्थं महागणपति पूजाञ्च कर्म करिष्ये। प्रेतपाणिशरणं प्रपद्ये सुसुदं बाधे शुभयन्नो अस्तु इति सङ्कल्प्य। Come forward. तरङ्गकलशाराधने विनियोगः। Put something inside, haldi inside, rice inside. हस्तेनाच्छाद्य ॐ कलशसमये विष्णुकण्ठे रुद्रसमानताः मूले तत्र स्तो ब्रह्मा मध्ये मातृगणास्थिताः कुक्षोदसागरा सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदजर्वेदः सामवेदो ह्यतर्मणः रसां समाहिताः अयं ते पूजार्थं धृतक्षयकारकाः गङ्गे जमुने चैव गोदावरी सरस्वती नर्मदा कावेरी जलेऽस्मिन् सन्निधिं कुरु अस्मिन् कलशे गङ्गादि सर्वतीर्थानावाहयामि तेन कलशोदकेन। देवानां च प्रोक्षा पूजाद्रव्याणि प्रोक्षा पूजामण्डं प्रोक्षा पूजास्थलानि प्रोक्षा तेनात्मानं च प्रोक्षा श्रेयजलं श्रीपुष्पं सर्जा आदौ निर्विघ्नार्थम् उत्तरोत्तराभिवृद्ध्यर्थं महागणपति आराधने विनियोगः। Chant inside Mahaganapati नमः। महागणपति पूजा फस्ट्। ॐ वागेशाद्या सुमनसः सर्वार्थानोपक्रमे यन्नत्वागतगत्या सुस्तन्नामयमुजाननं सुमकश्चेकदन्तश्च कपिलो गजकर्णिकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतर्गणाध्यक्षः पालचन्द्रो गजाननः द्वादशैता नामानि यः पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नः समुदायते। शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थमृतसुरैरपि सर्वविघ्नजय तस्मै गणाधिपते नमः। ॐ गणानां त्वा गणपतिं नमामहे कविं कवीनापमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदा आनशृण्वन्नोतिभिः सीदसादनम् अस्मिन् बिम्बे ॐ भूः ॐ भुवः ॐ सुवः ॐ भूर्भुवस्वः। महागणपतिं ध्यायामि, आवाहयामि, स्थापयामि, पूजयामि। आवायत महागणाधिपतये नमो नमः। आवायत महागणपते नमो नमः। ध्यायामि, ध्यानं समर्पयामि, आवाहयामि, रत्नमयसिंहासनं समर्पयामि। पादारविन्दयोः पाद्यं पाद्यं समर्पयामि, हस्तारविन्दयोः अर्घ्यमर्घ्यं समर्पयामि, मुखारविन्दयोः शुद्ध आचमनं समर्पयामि, समर्पयामि स्नानम्। अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वायस्परेत् पुण्डरीकाक्षं सवाह्य अभ्यन्तरशुचिः शुद्धोगस्नानं समर्पयामि, स्नानानन्तरं शुद्धान् समर्पयामि, आचमान्तरं परिमलपत्रपुष्पाणि समर्पयामि, वस्त्रोपवीताभरणार्थं पुष्पाणि समर्पयामि। गन्धद्वारां द्वारादर्शामित्यपुष्टाङ्करेषिणीम् ईश्वरैकं सर्वभूतानां तामिहोतः प्रेष्यं दिव्यपरिमलगन्धं समर्पयामि। 2 times हळदी, 2 times कुङ्कुम, 2 times सिन्दूर। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। हरिद्राचूर्णं समर्पयामि, कुङ्कुमचूर्णं समर्पयामि, सिन्धूराणि समर्पयामि, अक्षतानि समर्पयामि, पुष्पमालिकान्ते पुष्पाणि समर्पयामि। अथ पुष्पैः पूजयामि। ॐ सुमुखाय नमः, ॐ एकदन्ताय नमः, ॐ कपिलाय नमः, ॐ गजकर्णिकाय नमः, ॐ लम्बोदराय नमः, ॐ विकटाय नमः, ॐ विघ्नराजाय नमः, ॐ धूमकेतवे नमः, ॐ गणाध्यक्षाय नमः, ॐ फालचन्द्राय नमः, ॐ कुमारगुरवे नमः, ॐ मूषिकवाहनाय नमः, ॐ सर्वसिद्धिप्रदायकाय नमः, महागणाधिपतये नमो नमः। नानाविधपरिमलपत्रपुष्पाणि समर्पयामि। दशाङ्गमिति धूपः लैतदीय। अगरबत्ती। आवायत महागणपते नमो नमः। दिव्यधूपमाघ्रापयामि, साक्षात् प्रत्यक्षदीपं दर्शयामि। धूपदीपानन्तरम् आचमनीयं समर्पयामि, आचमान्तरं परिमलपत्रपुष्पाणि समर्पयामि। नैवेद्यार्थे प्रोक्षापरिषच्च पुण्डरीकाक्षाय नमो नमः। रतन्त्वा परिषञ्चामि। सो 5 times प्रथमात्मे नमः, द्वितीयात्मे नमः, तृतीयात्मे नमः, चतुर्थात्मे नमः, प्राणाय पञ्चभूतात्मने नमो नमः, महागणपते नमो नमः। काश्मीरफलं नैवेद्यं समर्पयामि, ताम्बूलं नैवेद्यं समर्पयामि, हिरण्यगर्भाय नमः। कायिन्स् सुवर्णपुष्पदक्षिणान् समर्पयामि, समस्त उपचारपूजान् समर्पयामि। सर्वमङ्गलप्राप्त्यर्थे मङ्गलनीराजनम्। गणपते महागणपते नमो नमः। नीराजनं दर्शयामि, नीराजनन्तरं शुद्ध आचमनीयं समर्पयामि, आचमान्तरं परिमलपत्रपुष्पाणि समर्पयामि, धारयामि, नमस्करोमि। बोलो श्री महागणपति की जय। ॐ गणानां त्वा गणपतिं हवामहे, गणपतिमिति गणापतिं हवामहे, कविं कवीनामुपमश्रवस्तमम् उपमश्रवस्तममित्युपमश्रवः तमम् ज्येष्ठराजब्रह्मणां ज्येष्ठराजमिति ज्येष्ठराजम् ब्रह्मणां ब्रह्मणः ब्रह्मणस्पते पतानः शृण्वन्नोतिभिः ओतिभिर्त्योतिभिः सीदसादनं सादनमिति सादनम्। महागणपते नमो नमः। वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि। अन्यथा शरणं नास्ति त्वमेव शरणं रक्ष रक्षो गणाधिपा। संस्कारान् समर्पयामि। मनोरथां प्रार्थयामि। रिपीट्। ओम विघ्नेश विधि मार्तांड चंद्र उपेन्द्रादि वंदित नमस्ते गणपते तुभ्यं ब्रह्मणां ब्रह्मणस्पते महागणपते नमो नमः। मनसाभीष्ट प्रार्थना समर्पयामि। तत्पुरुषा विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। गणपते नमः। प्रसन्नार्घ्यं समर्पयामि। अनया पूजया महागणपति सुप्रीत सुप्रसन्ना वरदा भवतु। गणपतये नमो नमः। छत्र चामराजते सर्वोपचार पूजां समर्पयामि। महागणपतये नमो नमः। यथास्थानं यथासुखं प्रतिष्ठापयामि। शोभनार्थे क्षेमाय पुनरागमनाय च। अस्य यजमानस्य सा कुटुम्बस्य विघ्नेश्वर महागणपति परिपूर्ण अनुग्रह प्रसाद फलसिद्धिरस्तु। समस्त सन्मङ्गलानि भवन्तु। अथ दुर्गापूजाख्यं कर्म करिष्ये। ॐ जातवेदसे सुनमाम सोममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावेव सन्तन्तरितात्यग्निः तामग्निवर्णान् तमसा ज्वलन्तीं वैरोचनीं कर्मफले दुर्गाः दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसुतरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् दुर्गाणि विश्वाः ओष्टवृत्ते बहुलान उर्वे भवातोकाय धनयाय श्रियोः विश्वान्यो दुर्गः जातवेदस्यन्धन्ननावातऋतादवर्षे अग्ने अत्र वर्मनसा गणानो अस्माकं मोद्यविजातनोनाकं सहमानमग्रमग्निगं भवेम परमासुतस्तात् स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो जगतात्यग्निः रत्नाविगमेभ्योऽध्वरेषनाथहोतानगच्छत्सि सान्ताग्ने तनवं विप्रयस्वास्मभ्यञ्च सोमघमायस्व गोभिर्जुष्टमीजो निषिक्तन्द्रवेन्द्रविष्णोसञ्चरेम नागस्य भृष्टमभिसंवसा नो वैष्णवे लोकयमालयन्त आत्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गः प्रचोदयात्। विद्युद्धामसमप्रभा मृगपते स्कन्धस्थितां भीषणा कन्याभिः करवालकेटबलसद्दस्ताभिरासेविता हस्तैः चक्रधरासकेटपतकां श्रावङ्गणं तर्जने बिभ्राणामनलात्मिकां श्रीधरां दुर्गां त्रिनेत्रां भजे। अस्मिन् बिम्बे ओं भूः भुवः समहां भूर्भुवस्वः भगवत्याः श्रीदुर्गापरमेश्वरीं ध्यायामि। आवाहयामि स्थापयामि पूजयामि। दुर्गापरमेश्वर्यै नमो नमः। इदमासनम् इदमर्चनम्। आवायत श्री महाकाली महालक्ष्मी महासरस्वती दुर्गा परमेश्वर्यै नमो नमः। ध्यायामि ध्यानं समर्पयामि। आवाहयामि रत्नसिंहासनं समर्पयामि। पादारविन्दयोः पाद्यं पाद्यं समर्पयामि। हस्तारविन्दयोः अर्घ्यमर्घ्यं समर्पयामि। मुखारविन्दयोः आचमनीयम् आचमनीयं समर्पयामि। स्नानम् ॐ आपो इष्ठामयो भव स्नान ऊर्जे दधातन महेणायुधेयोऽवश्यपदमोरहतस्य भावे देहनः उजतीरिव मातरः तस्मादङ्गमापवश्यक्ष्यायुमथः आपो जनयथासनः। मलापकर्षणशुद्धोकस्नानं समर्पयामि। आदोपलपञ्चामृतस्नाने विनियोगः। ॐ आप्याय स्वसमेतुते विश्वतस्वमृष्टियम् भवावाजस्य सङ्गते अधिक्रावण्णोकारिषञ्जष्णारश्वस्य वाजिनः अभिनामकागरतप्रण आयोगं शितार्षतक्रमसज्ज्योतिरसतेजोदेवोपस्तपितात्मनातुच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः मधमातारुतायते मधक्षरन्ति छन्दवः माध्वी एन्नस्मन्पोषधेः मधनक्तपदायमधमत्पात्यपकमृतः मधव्योरस्मनस्पिता मधमान्नावनस्पतिर्मधमागम् मात्वेत्यावो भवन्तनः। तानः शिवा शर्करा सन्तु सर्वा आह अग्नेरेवश्चन्दकम् हिरण्यम् अभ्यस्तम्भोदमदम् वदासो सर्वानिधाय अचप्रेच्छम् बलदुम्बरेयम् आवायताभ्यो नमो नमः। फलपञ्चामृतस्नानं समर्पयामि। स्नानानन्तरम् शुद्धोकस्नानं समर्पयामि। स्नानानन्तरम् शुद्धाय समर्पयामि वस्त्रान्ते। दुर्गा परमेश्वर्यै नमो नमः। वस्त्रं समर्पयामि। यज्ञोपवीतं परमं पवित्रं प्रजापतेस्साजं पुरस्तातो आयुष्यमग्र्यं पदमञ्चप्रयज्ञोपवीतं बलमस्तु उपवीतं समर्पयामि। विराजं दर्शयामि। देवताक्षां धारयामि। नमस्करोमि। ॐ। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं कुर्वारुकमिव बन्धनान् महागणपतये नमो नमः। दुर्गापरमेश्वर्यै नमो नमः। वस्त्रं समर्पयामि, वेदं समर्पयामि, आभरणार्थं रैस् अक्षतान् समर्पयामि। आफर् 2 times हल्दी 2 अक्षतान् समर्पयामि। गन्धद्वारान्तरादर्शानित्यपट्टाङ्करेषणीम् ईश्वरेकं सर्वभूतानां तामिहोपह्वयेष्यम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायण नमोऽस्तुते। हरिद्राचूर्णं समर्पयामि, कुङ्कुमसिन्दूरं समर्पयामि। योपां पुष्पं वेदा पुष्पवामदावान् वशमान् भवति, चन्द्रमावापां पुष्पः पुष्पवामदावान् वशमान् भवति। पुष्पमालिकान्ते पुष्पान् समर्पयामि। अथ पुष्पैः पूरयामि। One person can do. ॐ श्री दुर्गा प्रीत्यर्थम् अष्टोत्तरपुष्पार्चने विनियोगः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृताय। ॐ दुर्गायै नमः। ॐ दारिद्र्यशमन्यै नमः। ॐ दुरितघ्ने नमः। ॐ दुरासदायै नमः। ॐ लक्ष्मी नमः। ॐ लज्जायै नमः। महाविद्याय नमः। ॐ श्रद्धायै नमः। ॐ पुष्टे नमः। ॐ स्वधायै नमः। ॐ सुधायै नमः। ॐ ध्रुवायै नमः। ॐ महारात्रे नमः। ॐ महामायाय नमः। ॐ मेधायै नमः। ॐ मात्रे नमः। ॐ सरस्वत्यै नमः। ॐ शिवाय नमः। ॐ शशिधराय नमः। ॐ शान्ताय नमः। ॐ शाम्भव्यै नमः। ॐ भूतदायिन्यै नमः। ॐ तामस्यै नमः। नियतायै नमः। ॐ नार्यै नमः। ॐ काल्यै नमः। ॐ नारायण्यै नमः। ॐ कलायै नमः। ब्राह्म्ये नमः। ॐ वीणाधराय नमः। ॐ वाण्ये नमः। ॐ शारदाय नमः। हंसवासिन्ये नमः। ॐ त्रिशूलिन्ये नमः। ॐ त्रिनेत्राय नमः। त्रेताय नमः। त्रेतामयाय नमः। शुभाय नमः। शङ्किन्ये नमः। चक्रिण्ये नमः। घोराय नमः। कराल्ये नमः। मालिन्ये नमः। मत्ते नमः। महेश्वर्ये नमः। महेश्वासाय नमः। महेशज्ञे नमः। मधुव्रताय नमः। मयूरवाहिन्ये नमः। नीलाय नमः। भारत्ये नमः। भास्वराम्बराय नमः। पीताम्बरधराय नमः। पीताय नमः। कौमार्ये नमः। तीव्रस्तन्ये नमः। रजन्ये नमः। राजन्ये नमः। ॐ रक्ताय नमः। ॐ गजन्ये नमः। घण्टिन्ये नमः। प्रभाय नमः। शुम्भज्ञे नमः। ॐ शुभगाय नमः। ॐ शुभ्रवे नमः। निशुम्भप्राणहारिण्ये नमः। कामाक्षे नमः। कामुकाय नमः। ॐ कन्याय नमः। रक्तबीजनिपातन्ये नमः। सासवदनाय नमः। सन्ध्याय नमः। साक्षिण्ये नमः। शाङ्कर्ये नमः। द्वितये नमः। भार्गव्ये नमः। वारुण्ये नमः। विद्याय नमः। धराय नमः। धरासुरार्चिताय नमः। गायत्रे नमः। गायक्षे नमः। गङ्गाय नमः। दुर्गाय नमः। गीतघनस्वनाय नमः। घनस्वनाय नमः। छन्दोमयाय नमः। चारभङ्ग्ये नमः। चन्दनप्रियाय नमः। हिरण्ये नमः। जाताय नमः। शाम्भव्ये नमः। अतराक्षस्ये नमः। वल्ये नमः। वल्लभाय नमः। वल्यङ्कृतमध्यमाय नमः। हरिरग्ने नमः। यारूढाय नमः। भूत्ये नमः। हरिहरप्रियाय नमः। वज्रास्ताय नमः। वरारोहाय नमः। वरविद्याय नमः। सर्वसिद्धे नमः। वरप्रदाय नमः। श्रीदुर्गापरमेश्वर्यै नमो नमः। अष्टोत्तरपुष्पार्चनपूजां समर्पयामि। ಶ್ರೀವತ್ಸ ಅವರೇ, ರಾಮಾಯಣ ಮತ್ತೆ ಸ್ವಾಮೀಜಿ ಇದ್ರ ಬಗ್ಗೆ ಮಾತಾಡ್ತಾ ಎಲ್ಲರಿಗೆ ಹೇಳ್ಬಿಡಿ, ಇಲ್ಲ ಹೊರಟ್ಬಿಡ್ತಾರಲ್ಲ. ಅವರೆಲ್ಲರಿಗೂ ರಾಮಾಯಣ ಇದೆ ಅಂತ ಹೇಳಿ, ರಾಮಾಯಣ ಭಜನ್ಸ್ ಎಲ್ಲ ಇದೆ ಅಂತ. ಓಂ ವನಸ್ಪತಿರೋತ್ಪನ್ನೋ ಗಂಧಾಜಗಂಧೋತ್ತಮಃ ಆಶ್ರಯ ಸರ್ವದೇವಾನಾಂ ಧೂಪಯಂ ಉದರಕ್ಷತಾಂ ಆವತಾಭ್ಯೋ ನಮೋ ನಮಃ। आवताभ्यो नमो नमः। दिव्यधूपमाग्रापयामि। साक्षात् प्रत्यक्षदीपम्। ग्रहणमङ्गलद्वीपं त्रैलोक्यविरापः पक्षादीपं प्रयच्छामि देवाय परमात्मने त्रयमां नरकाद्घोराज्योतिर्नमोऽस्तु ते। आवताभ्यो नमो नमः। एकार्थदीपं दर्शयामि। धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि। 3, 1, 2, 3, 4. Fruits and sweet. ಮಜಾ ಮಾಡ್ಬೇಕು 7 ಅಂತ. ಕೆಲಸ ಮಾಡ್ತಾ ಇದ್ದೇನೆ. ಡೌಟ್ ಮಾಡ್ತಾರೆ ಅಂತ ಅಷ್ಟೇ. Take water, sprinkle here and here. ಪ್ರೋಕ್ಷಾಪರಿಷಚ್ಚಾಪಂಡರೀಕಾಕ್ಷಾಯ ನಮೋ ನಮಃ. ಪ್ರಥಮ ಸತ್ಯನ ಪರಿಸಿಂಚಾಮಿ ಕಾಮಧೇನೋಸ್ಪರಾಮಿ ಅಮೃತಮಸ್ತಾಮೃತೋಪಸ್ತರಣಮಸಿ ಸ್ವಾಹ. ಶೋಪೇಟನ್ಸ್. ಓಂ ಪ್ರಥಮಾತ್ಮೇ ಮಹಾ ದ್ವಿತೀಯಾತ್ಮೇ ಮಹಾ ಓಂ ತೃತೀಯಾತ್ಮೇ ಮಹಾ ಓಂ ಚತುರ್ಥಾತ್ಮೇ ಮಹಾ ಓಂ ಪ್ರಾಣಾಯ ಪಂಚಭೂತಾತ್ಮನೇ ನಮೋ ನಮಃ. ಆಹ್ವಾಯಿತ ಶ್ರೀ ದುರ್ಗಾ ಪರಮೇಶ್ವರಿ ನಮೋ ನಮಃ. ಕಾಶ್ಮಿತಫಲಂ ನೈವೇದ್ಯಂ ಸಮರ್ಪಯಾಮಿ. ಸಪಾದಪಕ್ಷಂ ನೈವೇದ್ಯಂ ಸಮರ್ಪಯಾಮಿ. ತಾಂಬೂಲಂ ಸಮರ್ಪಯಾಮಿ. ಹಿರಣ್ಯಗರ್ಭಾಯ ನಮೋ ನಮಃ. ಕಾಯಿನ್ಸು. ಸುವರ್ಣಪುಷ್ಪದಕ್ಷಿಣಾನ್ ಸಮರ್ಪಯಾಮಿ. ಸಮಸ್ತೋಪಚಾರಪೂಜಾನ್ ಸಮರ್ಪಯಾಮಿ. ಸರ್ವಮಂಗಲಪ್ರಾಪ್ತ್ಯರ್ಥೇ ಮಂಗಳನೀರಾಜನಂ. ಓಂ ಹಿರಣ್ಯಪಾತ್ರಂ ಪೂರ್ಣಂ ದದಾತಿ ದದಾತಿ. ಆವಾಯದಷ್ಟೇ ದುರ್ಗಾ ಪರಮೇಶ್ವರಿ ನಮೋ ನಮಃ. ನೀರಾಜನಂ ದರ್ಶಯಾಮಿ. ನೀರಾಜನಂತರಂ ಶುದ್ಧ ಆಚಮನೀಯಂ ಸಮರ್ಪಯಾಮಿ. ಆಚಮಾಂತರಂ ಪರಿಮಳಪತ್ರಪುಷ್ಪಾಣಿ ಸಮರ್ಪಯಾಮಿ. ದೇವತಾ ರಕ್ಷಾಂ ಧಾರಯಾಮಿ. ನಮಸ್ಕರೋಮಿ. Here here yes take the aarti, take the aarti like this. Shri Durga Parameshwari key Jai. Can you stand up? ಓಂ ಯೋಪಾಂ ಪುಷ್ಪಂ ವೇದ ಪುಷ್ಪವಾಂ ಪ್ರಜಾವಾನ್ ಪಶುಮಾನ್ ಭವತಿ. ಚಂದ್ರಮಾ ವಾಪಾಂ ಪುಷ್ಪಂ ಪುಷ್ಪವಾನ್ ಪ್ರಜಾವಾನ್ ಪಶುಮಾನ್ ಭವತಿ. ರಾಜಾಧಿರಾಜಾಯ ಪ್ರಸಖ್ಯ ಸಾಹಿನೇ ನಮೋ ವಯಂ ವೈ ಶ್ರವಣಾಯ ಕುರ್ಮಹೇ ಸಮೇ ಕಾಮಾನ್ ಕಾಮಕಾಮಾಯ ಮುಖ್ಯಂ ಕಾಮೇಶ್ವರೋ ವೈ ಶ್ರವಣೋ ಧಾತೋ ಕುಬೇರಾಯ ವೈ ಶ್ರವಣಾಯ ಮಹಾರಾಜಾಯ ನಮಃ. ಯೋ ವೇದಾದೌ ಸ್ಮರಃ ಪ್ರೋಕ್ತೋ ವೇದಾಂತೇತ ಪ್ರತಿಷ್ಠಿತಃ ತಸ್ಯ ಪ್ರಕೃತಿಲೀನಸ್ಯ ಪರಸ್ಸ ಮಹೇಶ್ವರಃ. ಪರಮೇಶ್ವರ್ಯೇ ನಮೋ ನಮಃ. ವೇದೋಕ್ತಪದಪುಷ್ಪಾಂಜಲಿಂ ಸಮರ್ಪಯಾಮಿ. ಅನ್ಯಥಾ ಶರಣಂ ನಾಸ್ತಿ ತ್ವಮೇವ ಶರಣಂ ಮಮ ತಸ್ಮಾತ್ ಕಾರುಣ್ಯಭಾವೇನ ರಕ್ಷ ರಕ್ಷ ಜಗದೀಶ್ವರಿ. ಆತ್ಮಸಂಸ್ಕಾರಾನ್ ಸಮರ್ಪಯಾಮಿ. ಮನೋರಥಾಂ ಪ್ರಾರ್ಥಯಾಮಿ. ರಿಪೀಟ್. ಯಾ ದೇವಿ ಸರ್ವಭೂತೇಷು ಮಾತೃರೂಪೇಣ ಸಂಸ್ಥಿತ ನಮಸ್ತಸ್ಯೈ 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 ನಮೋ ನಮಃ. ಯಾ ದೇವಿ ಸರ್ವಭೂ.